श्रीमन्नारायणीयं तोम्बन्मिदवदशकं ब्रह्मवलनजगदुत्पत्यादिवर्णनं यस्मिन्नेतद्विभातं यत इदमभवध्येन चेतं य एतद् तस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूर दूरे पुनरपि मनसां यस्य देवामुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे तस्मै नमस्ते जन्माथो कर्म नामा स्फुटमिह गुणदोषादिकं वानयस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतररूपोऽवभात्यद्भुतात्मां तस्मै कैवल्यधाम्नि पररसपरिपूर्णाय विष्णो नमस्ते नोतिर्यञ्चं न मर्त्यं न च सुरमसुरं न श्रियं नो पुमांसं न द्रव्यं कर्मजातिं गुणमपि सदसद्वापि ते रूपमाहुः शिष्टं यस्यान्निषेधे सति निगमशतैर्लक्षणावृत्तितस्तत् कृच्छेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते मायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाध्यैरपि सकलजगस्वप्नसङ्कल्पकल्पम् भूयसंहृत्य सर्वं कमट इव कालशक्त्या गम्भीरे जायमाने विते मिरो भासि तस्मै नमस्ते शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचितात्मभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते सत्त्वेनासत् तया वा न च खलु सदसत्वेन निर्वाच्यरूपा धत्ते या साववेद्य गुणफणिमतिवद्विश्व दृश्यावभासं विद्यात्वं सैव याता श्रुतिवचनलवैर्यत्कृपास्यन्दलाभे संसारण्यसद्य तस्मै नमस्ते भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत्तत्त्वे सञ्चित्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुः प्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते देति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजाद्याः पुनरुचितबलीनाहरन्ते येनैवारोपिताः प्राङ्निजपदमपि ते चावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्णकूर्मः प्रणामम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्यक्षरस्यैकवाच्यं त्रिशानामैक्यरूपं त्रिभिरपि निगमैर्घीयमानस्वरूपं तिस्रोऽवस्ताविदन्तं त्रियुगजनिजुषम् त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरह मनिषं योगभेदैर्भजे सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारम् निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां दुर्वारं द्वादशारं त्रिशतपरिमिळत् षष्टिपर्वाभिवीतं सम्भ्रां यत् क्रूरवेगं क्षणमनुजगदाच्छिद्य सन्धावमानं चक्रं ते कालरूपं व्यतयतु न तु मां त्वत्पदैकावलम्बं पवनपुरपते पाहि सर्वमयौघात् जगदुत्पत्त्यादिवर्णनमु अनु तम्बद् एदव दशकं समाप्तं नारायण नारायणगोविन्द श्रीमन्नारायण नारायणगोविन्द नारायण नारायणगोविन्द लक्ष्मीनारायण नारायण गोविन्द